ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిశ్చేదసాదనం. మహాగణపతే నమః. प्रणो देवी सरस्वते वाजेर्भिर्वाजिनीमते. ओम श्री गणेशाय नमः. ओम श्री गुरुभ्यो नमः. ओम श्री सरस्वत्यै नमः. ओम श्री वाग्देवै नमः. श्री रुद्रप्रश्नः. ओम नमो भगवते रुद्राय. ओम नमस्ते रुद्रमन्यव उतो न इषवे नमः. नमस्ते अस्तु धन्वने भावोभ्यामुते नमः. याता इष शिवतमा शिवं भवते धनुः. शिवा सर्व्या यातवातया नो रुद्रमलया. याते रुद्रशिवा तनोरघोरा पापकाशिनी. दयानुष्ठनुवा शन्तमया गिरिशन्ता विचाकसीः. यामिषं गिरिशन्तास्ते विवर्षस्तवे. शिवां गिरित्रतां कुरु माहि कंसी पुरुषं जगत्. शिवेन वचसा त्वां गिरीशाश्च वदामसि. यथा नः सर्वं जगद अक्षगं सुमना असतम्. अद्य ओचदधिवक्ता प्रथमो दैव्योऽभिषक्. अयेगश्च सर्वाञ्चम्बयः सर्वाश्च यातु धान्यः. असो यस्ताम्रो अरुण उत बभ्रुसुमङ्गलः. ये चेमागं रुद्रा अवितो दिक्षो शिता सहस्रशो वैशाखं हेडहीमयीम्. असो यो वसर्पते नीलग्रीवो विलोहितः. उतेनं गोपा अद्रशन्द्रशन्नदहार्यः. उतेनं विश्वभूतानि सदष्टो मलयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुसे. अतो ये अश्वत्वानोऽहं तेभ्यो करं नमः. प्रमञ्च जन्मस्त उभयो रात्र्योर्जाम्. याश्च ते हस्त इषवः परता भगवो उपाम्. अवदत्य जनस्तगं सहस्राक्षसते सुदे. यशेर्यशल्यानां मुखास्यो न सुमना भव. युज्यं धनुकपर्दिनो विशल्यो बाणवागुम्बुत. अनेशन्न शेषव आपुरश्य निसङ्गतिः. याते हेतुमिरुष्टमा हस्ते भगवते धनुः. तयास्मान् विश्वतस्तमा यक्ष्मया परिभुज. नमस्ते अस्ताय धायनाय तथाय दृष्णवे. उभभ्यामुते नमो भावुभ्यां तव धन्वने. परिते धन्वनो हेतिरस्मान् वक्तु विश्वतः. अतो य इषुदिस्तवारे अस्मन्निधेयितम्. शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिप्रान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यभावे सेनान्ये दिशां च पते. नमो नमो रक्षेभ्यो हरिकेशेभ्यः पशूनां पते. नमो नमः सस्पिञ्जराय त्रिशीमते. पतीनां पते. नमो नमो बभ्रुषाय विव्याधिनीनां पते. नमो नमो हरिकेशायोपवीतिने पुष्टानां पते. नमो नमो भवश्च हेते जगतां पते. नमो नमो रुद्राय तथा विने क्षेत्राणां पते. नमो नमः सूताय हन्त्याय वनानां पते. नमो नमो रोहिताय स्तपते वृक्षाणां पते. नमो नमो मन्त्रणे वाणिजाय कक्षाणां पते. नमो नमो भुवन्ते वारिवस्कृताय औषधीनां पते. नमो नमः उच्चैर्घोषाय कन्द्रयते पत्तीनां पते. नमो नमः कस्तवीताय धावते सत्त्वानां
पते नमः नमः सहमानाय निव्याधिन अव्याधीनां पते नमो नमः ककोपाय निसंगिणे स्तेनानां पते नमो नमः निसंगिण इषदे मते तस्कराणां पते नमो नमः वञ्चते परिवञ्चते स्थायूनां पते नमो नमः निचेरवे परिचर्याणां पते नमो नमो नमस्क्राविभ्यो जिगांसुतद्भ्यो मुष्णतां पते नमो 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 शिवद्भ्यो नक्तं चरद्भ्यः प्रकृथानां पते नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पते नमो नमः इष्मद्भ्यो धन्वाविभ्यश्च ओ नमो नमः आत्मनानेभ्यः प्रतिददानेभ्यश्च ओ नमो नमः आयुच्चद्भ्यो विश्रजद्भ्यश्च ओ नमो नमोषद्भ्यो विद्यजभ्यश्च ओ नमो नमः आशिनेभ्यः शयानेभ्यश्च ओ नमो नमः नमस्वद्भ्यो जाग्रद्भ्यश्च ओ नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च ओ नमो नमः सभापतिभ्यश्च ओ नमो नमो अश्वेभ्यो अश्वपतेभ्यश्च ओ नमः नमः अव्यादिनीभ्यो विधन्तिभ्यश्च ओ नमो नमः उगणाम्भ्यश्च हङ्गन्तिभ्यश्च ओ नमो नमो गच्छेभ्यो गच्छपतिभ्यश्च ओ नमो नमो व्रातेभ्यो रातपतिभ्यश्च ओ नमो नमो गणेभ्यो गणपतिभ्यश्च ओ नमो नमो विरूपेभ्य विश्वरूपेभ्यश्च ओ नमो नमो भव्यक्षुल्लकेभ्यश्च ओ नमो नमो रथेभ्यो रथेभ्यश्च ओ नमो नमो रथेभ्यो रथपतेभ्यश्च ओ नमो नमः सेनाभ्यः सेनानिभ्यश्च ओ नमो नमः रथभ्यः संग्रहित्रभ्यश्च ओ नमो नमस्तक्षभ्यो रथकारेभ्यश्च ओ नमो नमः कुलालेभ्य कर्मारेभ्यश्च ओ नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च ओ नमो नमः शुक्रद्भ्यो धन्वखद्भ्यश्च ओ नमो नमो मृगयोभ्यश्वनिभ्यश्च ओ नमो नमस्वपतिभ्यश्च ओ नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपते च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च तदन्मने च नमो गिरिशाय च शिपविष्टाय च नमो मेरुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो भ्राते च वरसीय च नमो वृद्धाय च संरद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाचिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्म्याय च चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पराजाय च नमो मध्यमाय च पगल्पाय च नमो जगन्याय च पत्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वयाय च कल्याय च नमः श्लोक्याय च चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च सुसेनाय च नमो द्वन्द्वभ्याय चाहनन्याय च नमो द्रष्टवे च प्रम्रशाय च नमो दूताय प्रहिताय च नमो निसंगिणे च स्वधीमते च नमस्तिक्ष्णे सवेचायुधिने च नमः सायुधाय च सुधन्वने च नमः श्रोत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः श्रद्धाय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय चावट्याय च नमो वर्षाय चावर्षाय च नमो मेघ्याय च वेद्यत्याय च नमः इन्द्रियाय च तप्याय च नमो वाद्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपते च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च
मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कुल्याय च नमः पार्याय च वर्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतर्याय चालद्याय च नमः षष्ठाय च फेन्याय च नमः श्रीकत्याय च प्रवाहाय च नमः इरिण्णाय च प्रवत्थाय च नमः किगुंशीलाय च क्षयणाय च नमः कपर्दिने च पुलस्ते च नमो गोष्ठाय च ग्रह्याय च नमस्तल्याय च घेह्याय च नमः काट्याय च गर्वरिष्ठाय च नमो हृदयाय च निमेष्टाय च नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः उर्व्याय च शूर्म्याय च नमः पर्णाय च पर्णसद्याय च नमो पगुरुमाणाय च विघ्नते च नमः आक्पेतते च लक्पेतते च नमो वाह किर्केभ्यो देवानागुम्रतेभ्यो नमो वीक्षणेभ्यो नमः इचिन्वत्केभ्यो नमः अनिर्हतेभ्यो नमः आमिवत्केभ्यः द्रापे अंधसस्पते दरिद्रनीललोहित येषां पुरुषाणां येषां पशूनां माभेर्मारमो एषा किञ्चनाममतम् या ते रुद्रशिवा तनुशिवा विश्वाहः वेषजीं शिवा रुद्रस्य वेषजीत या नो मृळो जीवसे इमागं रुद्राय तपसे कपर्दिने क्षयद्विराय प्रपरामहे मतिम् यथा नश्यमसचिपदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन्ननाद्रम् पलातो रुद्रो तु नमस्कृते क्षयद्वीराय नमसा विधेमते यच्चन्त्ययोच्चमनुरायते पिततश्यामतपरुद्रपणितो मानो महान्तमतमानो अर्भकं मानो क्षन्तमतमानो उक्षितम् मानो वधे पीतरं मोतमात्रं प्रियावानस्तु नमो रुद्रो रिरिषः मानस्तोक्यतनयमानो आयुषिमानो गोषुमानो अश्वेषु रीरिषः इरान्मानो रुद्रभामितो वजीर्हविष्मन्तो नमसा विधेमते आरत्ते खोग्नौत पुरुषग्ने क्षयद्वीराय सुं नमस्मेति अस्तु रक्षा च नो अदी च देव भ्रूयदा च नश्चर्म यच्च द्विर्पर्राः त्वहे सुतं गर्तसदं युवानां मृगं नाभीमवहत्नुमग्रम् बडाचरत्र रुद्रस्तमनो अन्यन्ते अस्मनिमपन्तु सेनाः पर्णो रुद्रस्य हेतिवृणक्त्वपरित्वेषस्य दुन्मतिरघायोः अवस्थिरमगवद्बलष्टविप्रस्तोकायतनयाय मृळयाम् मिरष्टम शिवतमो शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कत्तिं वसान आचर पीनाकं बिभ्रदागहीम् विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सस्रगं हेतयोन्यमस्मनिमपन्तु ताः सहस्राणि सहस्रदा भावोस्तव हेतयः दासामिशानो भगवः प्रचीनामुखक्रदें सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां देशागुं सहस्रयोजने वदन्मानि तन्मसेम् अस्मिन् महत्यण्डवेऽन्तरिक्षे भवा अजेम् नीलग्रीवाः शितिकण्ठाः सर्वा दक्षमाचराः नीलग्रीवाः शितिकण्ठादिवगं रुद्रा उपाश्रिताः ये वृक्षेषु सस्पिञ्जिरा नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशिखासकपर्धिनः ये अन्ये स्वेधन्ति पात्रेषु पिबतो जनान् ये पथां पतिरक्षय ऐलभृत यव्युधः ये तीर्थाणि प्रचरन्ति सृकावन्तो निसङ्गिणः ये एतावन्तश्च भूयागुं सच्च दिशो रुद्रावितस्थिरे येषागुं सहस्रयोजने वदन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वरसमेशवस्त्यभ्यो दश प्राच्यर्दश दक्षिणा दश पतेर्चिर्दशोदेर्चिर्दशोर्द्वादशतेभ्यो नमस्ते नो मृळयन्तु ते यं जिष्मो यश्च नो द्वेष्टि त्वम् ओझं वे ददामि।
त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमाबन्धना प्रत्योर्मुक्षिमामृतात् यो रुद्रो अग्नो यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना तस्मै रुद्राय नमो अस्तु तमस्तहे यस्विश्वतन्वा यो विश्वस्य क्षेतिपेक्षजश्च यक्ष्वा महेशो मनसाय रुद्रं नमो वीर्देवमसुरं दुवस्य अयं मे स्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजोऽयं शिवाभिमर्शनः एते सहस्रमेतं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायाय सर्वा नम यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां क्रन्त्रसे रुद्रो मा विशान्तकः येनान्येनान् सदा शिवम् ॐ शान्तिः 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 ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय।